हरिः ॐ। श्रीब्रह्मोवाच। नमो पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमो सदा सुतोषाय शिवरूपाय ते नमः। सदापराधक्षमिने सुखाय सुखदाय च दुर्लभं मानुषजन्ममिदं येन लब्धं माय वपुः सम्भावनीयं धर्मार्थे तस्मै पितरे नमः। तीर्थस्नानतपो होम जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणाममस्तवनात् कोटिः सह पितृतर्पणम् अश्वमेधः सतैतुल्यं तस्मै पित्रे नमः नमः। इदं स्तोत्रं पितृपुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातुर्दाय पितृसार्धादिनोऽपि वच। स्वजन्मदिवसे साक्षात् पितृग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादि वाञ्छितं। नानापकर्म कृत्वापि यशस्तौति पितरं स्तुतः सध्रुवं प्रविदाय एव प्रायश्चितं सुखी भवेत्। पितृप्रीतिकरैर्नित्यं సర్వకర్మాణ్యదార్హతిః. ఈ స్తోత్రంను కనుక రోజు నిత్యం మనం పఠించినట్లయితే, అందులోనూ ప్రస్తుతం నడుస్తున్న మహాలయ పక్షాలలో పఠించినట్లయితే అందరికీ మంచిది. దీనికి సంబంధించిన స్తోత్రము దాని యొక్క అర్థము కింద డిస్క్రిప్షన్లో ఇవ్వబడింది. హరి ఓం తత్సత్.